अर्जुनः अर्जुनः उवाच उवाच अथ अथ केन केन प्रयुक्तः प्रयुक्तः अयं अयं पापम् पापम् चरति चरति पुरुषः पुरुषः अनिक्छन अनिक्छन अपि अपि वार्ष्णेय वार्ष्णेय बलात् इवा, नियोजितः नियोजितः अर्जुन उवाच अर्जुन उवाच अथ कयुक्त अथ पुरुषः पापं चरति पुरुषः अनिच्छन्नपि वार्ष्णेय अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः बलादिव नियोजितः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छन्नपि वार्ष्णेय बलादिवनियोजितः अनिच्छन्नपि वार्ष्णेय बलादिवनियोजितः अर्जुन उवाच अथ केन प्रयुक्तोऽयम् पापं चरति पुरुषः अनिच्छन्नपि वार्ष्णेय बलादिवनियोजितः अर्जुन उवाच अथ केन प्रयुक्तोऽयम् पापं चरति पुरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः अर्जुन आस्क्ड Why is a person impelled to commit sinful acts even unwillingly as if by force or descendant of Vrishni Krishna Arjuna kelida ओ Varshneya ಅಂದರೆ ಕೃಷ್ಣ ಒಬ್ಬ ವ್ಯಕ್ತಿಯು ಇಷ್ಟವಿಲ್ಲದೆಯೂ ಸಹ ಬಲವಂತದಿಂದಲೋ ಎಂಬಂತೆ ಪಾಪಕೃತ್ಯಗಳನ್ನು ಮಾಡಲು ಏಕೆ ಪ್ರೇರೇಪಿಸಲ್ಪಡುತ್ತಾನೆ ಶ್ರೀ ಭಗವಾನ್ ಭಗವಾನ್ काम कामेश क्रोध क्रोध एष एश रज रज गुण गुण समवद महा महाशन अशन महा महा पा पाप्मा, पाप्मा विद्धि विद्धि एनम् एनम् इह इह वैरिणम् वैरिणम् श्रीभगवानुवाच श्रीभगवानुवाच काम एष क्रोध एष काम एष क्रोध एष रजोगुणसमुद्भवः रजोगुणसमुद्भवः महाशनो महापाप्मा महाशनो महापाप्मा विद्येन इह वैरिणम् विद्येनह वैरिणम् श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः महाशनो महापाप्मा विध्येनम् इह वैरिणम् महाशनो महापाप्मा विध्येनम् इह वैरिणम् श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः महाशनो महापाप्मा विध्येनम् इह वैरिणम्

ನೋ ದಿಸ್ ದ ಸಿನ್ಫುಲ್ಡ್ ಫ್ರಮ್ ದಟ್ ಇಸ್ ಮೋಡ್ ಆಫ್ ಲಸ್ಟ್ ಡಿಸೈರ್ಸ್ ದಟ್ ಇಸ್ ಮೀ ಗ್ರೋ ಪರಮಾತ್ಮನು ಹೇಳಿದ್ದು ಏನೆಂದರೆ ಕಾಮವು ರಜೋಗುಣದಿಂದ ಹುಟ್ಟಿ ನಂತರ ಕ್ರೋಧವಾಗಿ ರೂಪಾಂತರಗೊಳ್ಳುತ್ತದೆ ಮತ್ತು ಇದು ಈ ಪ್ರಪಂಚದ ಮಹಾಶತ್ರುವಾಗಿದೆ ರಜೋಗುಣದಿಂದ ಅಂದರೆ ಭಾವೋದ್ರೇಕದಿಂದ ನಮ್ಮಲ್ಲಿನ ಸ್ವಾರ್ಥ ಭಾವನೆ ಅಂದರೆ ನಾನು ಮತ್ತು ನನ್ನದು ಎಂಬುದು ಬೆಳೆಯುತ್ತದೆ ಎಂದು ಧೂಮೇನ ಧೂಮೇನ ಅವ್ರಿಯತೆ ವನ್ಹಿಹಿ वन ही ही यथा यथा आदर्शः आदर्शः मलेन मलेन च च यथा यथा उल्बेना उल्बेना आवृतः आवृतः गर्भः गर्भः तथा तथा तेन तेन इदम् इदम् आवृतम् आवृतम् धूमे नाव्रियते वन्हिर् धूमे नाव्रियते वन्हिर् यथा दर्शो मलेन च यथा दर्शो मलेन च यथोल्बेनावृतो गर्भः यथोल्बेनावृतो गर्भः तथा तेनेदमावृतम् तथा तेनेदमावृतम् धूमेनाव्रियते वह्निर्यथा दर्शो मलेन च धूमेनाव्रियते वह्नेर्यथा दर्शोमलेन च यथोल्बेनावृतो गर्भः तथा नेदमावृतम् यथोल्बेनावृतो गर्भः तथा ते धूमेनाव्रियते वह्निर् यथादर्शो मलेन च यथोल्बेनावृतो गर्भः तथा तेनेदमावृतम् धूमेनाव्रियते वह्निर्यथादर्शो मलेन च अर इज मास्क बै डस्ट एंड एंड एम्रियो इज कन्एम सिर्स नॉलेज गेट्स श्राउडेड बै डिजायर बेंकियो ಕನ್ನಡಿಯು ಧೂಳಿನಿಂದ ಮತ್ತು ಭ್ರೂಣವು ಗರ್ಭದಿಂದ ಮುಚ್ಚಲ್ಪಟ್ಟಂತೆ ಒಬ್ಬನ ಜ್ಞಾನವು ಬಯಕೆಯಿಂದ ಮುಚ್ಚಿಹೋಗುತ್ತದೆ